भव श्रीमदखण्डा श्रीविजयी भव श्रीविद्याधरि रागसुरेखा श्रीरागीधर श्रीपाद जय विजयी भव दिग्विजयी भव श्रीमदखण्डा श्रीविजयी भव माता सुमति वात्सल्यामृतपद जय विजयी भव दिग्विजयी भव श्रीमदखण्डा श्रीविजयी भव सत्यऋषीश्वर दुहितानन्दन पापनार्यनुत श्रीचरण जय विजयी भव दिग्विजयी भव श्रीमदखण्डा श्रीविजयी भव सवित्रमानवचयन पुण्यफल भरद्वाज ऋषिगोत्र सम्भव जय विजयी भव दिग्विजयी भव श्रीमदखण्डा श्रीविजयी भव दोषौपाधि देवलक्ष्मीगण संव्याबोधित श्रीचरण जय विजयी भव दिग्विजयी भव श्रीमदखण्डा श्रीविजयी भव पुण्यरूपिणी राजमाम्बसुत गर्भ पुण्यफल सञ्जाता जय विजयी भव दिग्विजयी भव श्रीमदखण्डा श्रीविजयी भव सुमती नन्दन नरहरिनन्दन दत्तदेव प्रभु श्रीपाद जय विजयी भव दिग्विजयी भव श्रीमदखण्डा श्रीविजयी भव पीठिकापुराधिचरिहारा मधुमति मङ्गलरूपा जय विजयी भव दिग्विजयी भव श्रीमदखण्डा श्रीविजयी भव दिगम्बरा दिगम्बरा श्रीपादवल्लभ दिगम्बरा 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 श्री साईनाथ दिगम्बरा लक्ष्मी नरसिंहराज जय विजयी भव दिग्विजयी भव श्रीमदखण्डा श्रीविजयी भव श्रीविद्याधरि रागसुरेखा श्रीरागीधर श्रीपादा जय विजयी भव दिग्विजयी भव श्रीमदखण्डा श्रीविजयी भव माता सुमति वात्सल्यामृत परिपोषित जय श्रीपाद जय विजयी भव दिग्विजयी भव श्रीमदखण्डा श्रीविजयी भव सत्यऋषीश्वर दुहितानन्दन पापनार्यनुत श्रीचरण जय विजयी भव दिग्विजयी भव श्रीमदखण्डा श्रीविजयी भव सवित्रवाटकचयन पुण्यफल भरद्वाज ऋषिगोत्र सम्भव जय विजयी भव दिग्विजयी भव श्रीमदखण्डा श्रीविजयी भव दोषौपाधि देवलक्ष्मीगण।